अद्य रविवासरः अस्ति। अद्य अमितः पठितुं न इच्छति। सः स्वमित्रैः सह कन्दुकक्रीडां क्रीडितुम् उत्सुकः वर्तते। तस्य मित्राणि अपि क्रीडाङ्गणे तस्य प्रतीक्षां कुर्वन्ति। अतः सः शीघ्रं पुस्तकं निधाय गृहात् बहिः धावति। तत्र सः पूर्णं दिनम् आनन्देन क्रीडायां यापयति। क्रीडित्वा श्रान्तः सन् सः मध्याह्ने गृहं प्रत्यागच्छति। माता तस्मै रोचकं भोजनं मिष्टान्नं च परिवेषयति। अद्य विद्यालयस्य गृहकार्यस्य कापि चिन्ता तस्य मनसि नास्ति। एवं सः रविवासरस्य अवकाशं सुखेन अनुभवति।